व्याख्या मुद्रा करसर सिज पुस्तक शंखचक्रे बिभ्रतभिन्नस्फुटिगुरुचिरे पुंडरीके निषण हमलान श्रीरमृतभृषरंशुभ प्लावयन्मा आविर्भूया दनघमहिमा मानसे वागधीश कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुख पटले संबद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुख पटलस्य संस्थापकः प्रबंधकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य अव्यय संज्ञा विधायकस्यैव अपरस्य सूत्रस्य तद्धितश्चास्त्र विभक्ति इत्यस्य व्याख्यानं भवति। एतस्य सूत्रस्य किं तात्पर्यम्? अत्र असर विभक्ति इति पदस्य किं तात्पर्यम्? एतत् सर्वम् अत्र विचारणीयं भविष्यति। अद्य सिद्धान्तकौमुद्याम् एतस्य विषये उक्तमस्ति, यस्मात् सर्वा विभक्तिर्नोत्पद्यते स तद्धितान्तः अव्ययम् स्यात्, परिगणनं कर्तव्यम्। तसिलादयः प्राक्पाशपः शस्प्रभृतयः प्राक्समासान्तेभ्यः अम् आम् कृत्वोर्थाः तसिवति नानाय इति। एवं रूपेण एतेषां गणना कृता वर्तते। तो अत्र परिगणिताः ये तद्धित प्रत्ययाः, तादृशः तद्धितान्त शब्दः अव्यय संज्ञां लभते अनेन सूत्रेण। तत्र असर्वविभक्तिः इत्यत्र बहुव्रीहि समासः भवति, तत्र सर्वाः विभक्तयः यस्मान् न भवन्ति इति बहुवचनान्त विग्रह न संभवति। अव्ययेभ्यः सप्तानां विभक्तीनां उत्पत्त्यभ्युपगमात् तत्र हि तद्धितश्च इति सूत्रे भाष्ये तत्र उल्लिखितमस्ति यत् द्विवचनैकवचने बहुषु बहुवचनम् इति सूत्रद्वयं विन्यस्य या ते तत्र सूत्रविन्यासं भङ्क्त्वा तत्र पृथक् सूत्रत्रयी करणीय। एकवचनम् इति एकं सूत्रं, द्वयोर्द्विवचनम् इति द्वितीयं सूत्रं, बहुषु बहुवचनम् इति तृतीयं सूत्रम्। यदा इत्थं न्यासः क्रियते तदा तत्र एकत्ववीक्षाम् एकवचनम् इति तस्य अर्थः न भवति, अपि तु सर्वत्र सर्वेभ्यः विभक्तिभ्यः सर्वेभ्यः प्रातिपदिकेभ्यः एकवचनम् उत्सर्गतः करिष्यते इति तत्र तादृशं स्वरूपम्। द्वितीयविवक्षां द्विवचनं, बहुत्ववीक्षां बहुवचनम् इति तस्य स्वरूपं भवति। द्विवयो अर्थे तस्य द्विवचन बहुवचने बाधके भवतः एकवचनम् इत्यस्य सूत्रस्य ततस्य एकवचनम् इत्येव इत्यनेन ज्ञाप प्रतिपदिकात् एकवचनं भवति इति सामान्य विधिना द्वित्वबहुत्वाभावे एकवचनम् इति लभ्यते। एवं द्विबहुत्वाभावे सति एकत्वे तद्भावे च एकवचनं भवति। तत्र द्वित्वबहुत्वयोः द्विवचन बहुवचनोपत्या ततः अन्यत्र एकवचन सिद्धत्वात् एकवचनमिति सूत्रं क्रमाद्यभावेपि प्रापणार्थं तत्र संपद्यते, तस्य उल्लेखः तथा भवति। अनेन किम् आयाति? तत्र येषां लिङ्गं विवक्षितं नास्ति, संख्या विवक्षितं नास्ति, एवं भूताः ये अव्ययशब्दाः सन्ति तेभ्यः एकवचनं प्रवर्तमानं विनिगमना विरहात् सर्वविभक्ति एकवचनं भवति। अर्थात् प्रथमा एकवचनं, द्वितीया एकवचनं, तृतीयैकवचनं, चतुर्थ्येकवचनं, पञ्चम्येकवचनं, षष्ठ्येकवचनं, सप्तम्येकवचनं च भवति। एवं रूपेण तथा प्रतिपादितम्।
अतएव तत्र अव्यादाप सुपः इत्यत्र सुपः इति तत्र प्रत्याहारः आश्रितः तस्मात् सर्वा विभक्तयः यस्मात् इति न विग्रह किंतु सर्व शब्दः अत्र सर्वः पटः दग्धः इतिवत् अवयव कार्ष्णे वर्तते एवं च सर्वाः वचनत्रयात्मिकाः विभक्तयः यस्मा नोत्पद्यन्ते किंतु एक वचनान्येव उत्पद्यन्ते एवं भूतः तद्धितान्तः अव्ययसंज्ञा स्यात् इत्यर्थः फलति एतस्य सूत्रस्य इति व्याख्यातं तत्र टीकाकारैः एवं सर्वत्र वचनत्रयात्मिकां सर्वा विभक्त तत्र यथा सिद्धांत कौमुद्यां या वृत्तिर् लिखिता वर्तते सर्वा विभक्तिर् नोत्पद्यते सर्वा नाम वचनत्रयात्मिका केवल एक वचनात्मिका विभक्ति उत्पद्यते सर्वा वचनत्रयात्मिका विभक्ति नोत्पद्यते एवं भूता यः तद्धितान्तः सः तत्र अव्ययसंज्ञां लभते इत्यर्थः सूत्रस्य तात्पर्यम् आगच्छति अत्र एवमेव व्याख्यानं यतो हि यद् व्याख्यानं सिद्धान्तकौमुद्यां कृतं वर्तते तत्सर्वं भाष्यानुसारी एव विद्यते अत्र वार्तिककारः कथयति असर्वविभक्ता विभक्तिनिमित्तस्योपसंख्यानम् असर्वविभक्ता विभक्तौ अविभक्तिनिमित्तस्योपसंख्यानं कर्तव्यं विना नान एतस्य किं तात्पर्यं तात्पर्यम् इत्थम् अस्ति यत् अत्र तद्धित प्रत्ययस्य अत्र अव्ययसंज्ञा भविष्यति किमर्थं तद्धितान्तस्य कथं न भविष्यति तत्र नियमः वर्तते संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्नास्ति अत्र तद्धितश्च सर्वविभक्ति इत्यत्र तद्धितम् उद्दिश्य अत्र अव्ययसंज्ञा विधीयते अतः संज्ञाविधिरस्ति फलतः संज्ञाविधौ प्रत्ययग्रहणे अत्र तद्धित प्रत्ययस्य ग्रहणं वर्तते तत्र तदन्तविधिप्रतिषेधात् केवलं तद्धितस्यैव अत्र अव्ययसंज्ञा प्राप्ता भविष्यति किन्तु प्रयोजनं सर्वनामाव्ययसंज्ञायामिति वाचनिकः इति तत्र तदन्त विधि भवति तेन तदन्तस्य अव्ययसंज्ञा विज्ञायते इति अत्र कैयटः प्रतिपादयति एवमेव यद्यपि वृत्तिकारः अर्थात् काशिका वृत्तिकारः अत्र प्रतिपादयति असर्वा विभक्तिर्यस्य सः असर्वविभक्ति तत्र यस्य तद्धितस्य असर्वा विभक्ति कार्या यस्मान् न सर्वविभक्ति उत्पद्यते इत्यर्थः तदा न दोषः एवं रूपेण तत्र प्रतिपादितम् यदा तु यस्य तद्धितस्य उत्पत्तो निमित्तत्वेन असर्वा विभक्तिः आश्रितः स असर्वविभक्तिः यथा सर्वज्ञान इत्यत्र द प्रत्ययस्य प्राप्यति सप्त तत्र त्रल् प्रत्ययस्य पञ्चम्या तसिल् तसिल् प्रत्ययस्य एतत् तर्हि अत्र किं स्यात् एषेषां तत्र ततः तदा यदा एतेषां तु अव्ययसंज्ञा स्यात् अनेन सूत्रेण किन्तु विना नाना एते यत्र प्रतिनियता काचित् विभक्तिः नाश्रितः वर्तते तत्र कथं स्यात् अतैव असर्वविभक्ति इत्यस्य अत्र अतिव्याप्तिः स्यात् एतस्मिन् सूत्रे एवमेव यत्र विभक्तिः तत्र निश्चिता वर्तते यथा दक्षस्य अपत्यं पुमान् दाक्षिः इत्यत्र केवलं षष्ठी भक्तिरेव निमित्तत्वेन क्रियते एतस्यापि तत्र सर्व अव्ययसंज्ञा स्यात् अतः अत्र कैयटः एतस्य असर्वविभक्तिपदस्य अर्थं विदधाति अश्रूयमाण विभक्तिकम् अव्ययम् विभक्तित्युच्यते अश्रूयमाण विभक्तिकम् अव्ययम् अव्यक्तित्युच्यते तो अत्र अश्रूयमाण विभक्तिकम् अव्ययम् अविभक्ति इत्युच्यते यदा इत्थं क्रियते तदा विना नाना इत्यस्य अनयोरपि ग्रहणं भवति तो तन्निमित्तस्य यः शिष्यते न च प्राप्नोति तस्य उपसंख्यानं कर्तव्यं तेन सामान्येन अभक्तिनिमित्तस्य संज्ञा करणीया एवं विशाल विसङ्कटादीनामपि प्रसंगात् भवति इति सर्वम् अत्र कैयटेन प्रतिपादितं तस्यैव प्रतिपादनं
नाग भट्टेनापि विहितं वर्तते। अत्र प्रश्नः भवति तत्र बिना नाना इत्यत्र कथं न स्यात्, एतस्मिन् विषये तत्र प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति। तस्य उत्तरमपि वार्तिककारः वदति तत्र सर्वविभक्तिर्ह्य विशेषा, सर्वविभक्तिर्हेष भवति, किं कारणम् अविशेषेण विहितत्वात्, बिना नाना इत्यत्र सर्वविभक्तेः प्राप्तिर्भवति इति कृत्वा अविशेषेण विहितत्वात् अत्र न स्यात्। त्रलादीनां च उपसंख्यानं, त्रलादीनां च उपसंख्यानं कर्तव्यम्, अतः त्रल प्रत्ययः यत्र भवति तस् प्रत्ययः यत् भवति आदित्येन तस्य प्रत्ययस्यापि दायिति प्रत्ययस्यापि उल्लेखः करणीयः। तो तत्र यत्र ततः यतः अत्र एतेषां तत्र ग्रहणं भवति। तत्रोच्यते ननु च विशेषे एते विधीयन्ते, अत्र विभक्ति विशेषे एतेषां तत्र विधानं भवति, पञ्चम्यास्तसिल सप्तम्यास्त्र तदा उच्यते। एवमेव नास्ति यत् केवलं विशेषे एतेषां विधानं भवति, अत्र अपरमपि एकं सूत्रं वर्तते इतराभ्योपि दृश्यन्ते, अर्थात् भवदादि प्रयोगेपि त्रलादि प्रत्ययानां स्थितिर्भवति। अनेन ज्ञायते तत्र त्रलादीनां यत्र एतेषां तत्र उपसंख्यानं करणीयम्, अर्थात् एतेषाम् अभ्यसंज्ञा भवति। अत्र पुनः अविभक्तिशब्दस्य विषये चर्चा अत्र भाष्यकारेण क्रियते। यदि पुनः अविभक्तिशब्दः अव्ययसंज्ञो भवति इत्युच्यते, यदा अविभक्तिशब्दः यस्मात् सर्वाविभक्तिनोत्पद्येयं भूता यः शब्दः तस्य अव्ययसंज्ञा भवति तद्धितान्तस्य शब्दस्य, तदा अविभक्ता वितरेतराश्रयत्वात् अप्रसिद्धिः। अत्र अनुन्याश्रय दोषः स्यात्। कथम्? अविभक्तो इतरेतराश्रयत्वात् अप्रसिद्धि संज्ञायाः, अर्थात् अविभक्तौ इत्युच्यमाने इतरेतराश्रयत्वात् अत्र संज्ञायाः अप्रसिद्धि, संज्ञा अर्थात् अव्ययसंज्ञा प्रसिद्धि स्यात्। तत्र कथम् अनुन्याश्रय दोषः भवति? का इतरेतराश्रयता? सति अविभक्तये संज्ञया भवितव्यम्, संज्ञया च अविभक्तित्वं भाप्यते, तद् इतरेतराश्रयं भवति, इतरेतराश्रयाणि च न प्रकल्पन्ते। अर्थात् यदा सः तद्धितान्तशब्दः अविभक्तिकः भवति तदा तस्य अव्ययसंज्ञा भवति। यदा अव्ययसंज्ञा भवति तदाभ्यादाप सुपः इति सूत्रेण सर्वासां विभक्तीनां लोकः सत्त्वात् अत्र अविभक्तित्वं निष्पाद्यते, अर्थात् अव्ययसंज्ञायां जाता एव अविभक्तित्वम्, अविभक्तित्वे सति तत्र संज्ञया भवितव्यम्। एवं रूपेण अत्र अनुन्याश्रयदोषः आपतति। अनुन्याश्रयाणि च कार्याणि न प्रकल्पन्ते इति भाष्यकारः पूर्वे उक्तवान्, अतएव अत्रापि स्मारयति इतरेतराश्रयाणि च न प्रकल्पन्ते, अर्थात् इतरेतराश्रयाणि कार्याणि शास्त्राणि कार्याणि न प्रकल्पन्ते, अर्थात् येषु शास्त्रेषु अनुन्याश्रयदोषः भवति तानि शास्त्राणि सूत्राणि शास्त्राणि कार्याणि न प्रकल्पन्ते इत्यर्थः, तेन लक्ष्यसिद्धिरेव न स्यात्। अग्रे भाष्यकारः पुनः अपि अथवेत्यादिना प्रतिपादयति अलिङ्गम् असङ्ख्यम् इति वा इति वार्तिक व्याख्यानावसरे, अथवा अलिङ्गम् असङ्ख्यम् अव्ययसंज्ञं भवति इति वक्तव्यम्। यत् अलिङ्गं भवति असङ्ख्यं भवति, अर्थात् यत्र लिङ्गस्य विवक्षा नास्ति, संख्यायाः विवक्षा नास्ति, एवं भूता यः तद्धितान्तशब्दः तस्य अव्ययसंज्ञा भवति अनेन सूत्रेण इति वक्तव्यम्। तदा भाष्यकारः कथयति एवमपि इतरेतराश्रयमेव, अत्रापि अनुन्याश्रयदोषः भवति। कथं तत्र अनुन्याश्रयदोषः आपतति? यत्र का इतरेतराश्रयता इति प्रश्नेन तत्र सूचयति भाष्यकारः अनुन्याश्रयदोषं कथं भवति इति उपपादयति।
सति अलिंग संख्यत्ते संज्ञया भवितम् यदा तस्य किमपि लिंगम न वियोक्षितम् भवति कापि संख्या वियोक्षिता न भवति भूता यः तदितान्त शब्दः तस्य अव्ययसंज्ञा भवति कदा तत्र अलिंगत्वम् असंख्यात्वम् च विवक्ष्यते यदा तस्य अव्ययसंज्ञा भवति तेन कथम् तत्र यदा अव्ययसंज्ञा स्यात् अलिंग संख्यात्वम् तत्र स्यात् यदा अलिंग संख्यात्वम् स्यात् तदा अव्ययसंज्ञा स्यात् एवं रूपेण अत्र इतरेत्राश्रयः दोषः आपतति इतरेत्राश्रयाणि च कार्याणि न प्रकल्पन्ति इति भाष्यकारः पुनः तथैव उच्यते अत्र किं करणीयम् तदा उच्यते नेदं वाचनिकम् अलिंगता असंख्यता च अर्थात् कुत्रापि वचन रूपेण इत्थं न पठितं वर्तते यत् अलिंगम् असंख्यम् यद् वर्तते प्रातिपदिकम् तस्यैव अव्ययसंज्ञा भवति तर्हि कथम् तत्र अलिंगम् असंख्यम् वा तत्र ज्ञायते कथम् अलिंगत्वम् असंख्यत्वम् तत्र भवति इति प्रश्नः भवति किं तर्हि इत्यादिना एतस्य उत्तरं वदति भाष्यकारः स्वाभाविकम् एतत् अयम् स्वभावः तस्य शब्दस्य यत्र तत्र संख्या वियोक्षिता न भवति अव्यय विषये न च संख्या वियोक्षिता भवति न च लिङ्गं वियोक्षितं भवति कथं तत्र यद्यपि सर्वे शब्दाः तत्र प्रातिपदिकत्वात् स्वार्थद्रव्यलिङ्गसंख्याकारकाणि तेषाम् अर्थः भवति किन्तु कदाचित् किं भवति एतैः सर्वैः अर्थैः केचन शब्दाः युज्यन्ते केचन शब्दाः न युज्यन्ते ये युज्यन्ते तेषाम् अव्ययसंज्ञा न भवति ये न युज्यन्ते तेषाम् अव्ययसंज्ञा भवति तथा भाष्यकारः प्रतिपादयत्यपि तद्यथा समानम् इह मानानां चाधीयानानां च केचित् अर्थैः युज्यन्ते अपरेण तत्र किम् अस्माभिः कर्तुं शक्यं स्वाभाविकमेतत् अर्थात समानम इह मानानाम समान विषयता येषां शब्दानां वर्तते या एवं भूताः जनाः ये तत्र सामान्येन तत्र अधीयानः सन्ति तो केचन तत्र यद्यपि अध्यापकः सर्वान् तथैव उपदिशत् तो केचन तस्य शास्त्रस्य शब्दस्य पंक्तेर्वा यम अर्थम् उपाध्यायः आचार्यः वदति तं सम्यक्तया ते धारयन्ति केचिन् अल्पं धारयन् केचिन् किमपि न धारयन्ति तथैव अत्र समानम् इह मानानां चाधीयानानां च केचित् अर्थैः युज्यन्ते अपरेण तत्र आचार्यः उपाध्यायः न किमपि कर्तुं शक्नोति तेषां तादृशस्वभावः वर्तते स्वभावरीत्या एव ते तत्र अर्थम् अर्थ युज्यन्ते अथवा न युज्यन्ते तो तत्र किमस्माभिः कर्तुं शक्यं स्वाभाविकमेतत् तत्तर्हि वक्तव्यं भवति अलिङ्गम् असंख्यम् इति तो अत्र प्रश्नः भवति किं तर्हि अलिङ्गम् असंख्यम् अव्ययं भवति इति वक्तुं शक्यते वा इति वचनमेव स्वीकरणीयं तर्हि न वक्तव्यं कथं तस्य ज्ञानं स्यात् सिद्धं तु पाठात् पाठाद्वा सिद्धमेतत् अर्थात् तथा पाठः क्रियते कथं पाठः कर्तव्यः तत् तेषां परिगणनं विददाति भाष्यकारः एते प्रत्ययान्ताः तद्धित प्रत्ययान्ताः शब्दाः अनेन सूत्रेण अव्ययसंज्ञां लभन्ते केच ते सन्ति तत्तशिलादयः प्राक् पाश्यतः अर्थात् पंचम्यास तसिल इत्यस्मात् आरभ्य प्राक् पाशव पाशव प्रत्यय पर्यन्तम् ये प्रत्ययः कथिताः सन्ति तादृश तद्धित प्रत्ययान्तराः शब्दाः अव्ययसंज्ञां लभन्ते एवं षष् प्रभृतयः प्राक् समासान्तेभ्यः अत्र षष् प्रभृतयः अर्थात् शश प्रत्ययात् आरभ्य समासान्ताः
इत्यधिकारात् पूर्वम् ये प्रत्याह कथिताः सन्ति तेपि अव्यय संज्ञां लभन्ते। एवमेव मान्तः, मान्तः प्रत्ययः यथात्र अम् प्रत्ययः आम् प्रत्ययः, एवम् अत्र तसि प्रत्ययः, प्रतियोगे पञ्चम्यास्तसि तेनैक दिक्तसिश्च इति सूत्रेण अत्र विहितः तसिवति इति प्रत्ययः। कृत्रोर्थः, कृत्रोर्थः प्रत्ययः, कृत्वसुज् प्रत्ययः, सुज् प्रत्ययः, धौ प्रत्ययः, एवं तत्र न प्रत्ययः नाय प्रत्ययः, एवं भूताः ये प्रत्ययः अत्र कथिताः सन्ति तादृशप्रत्ययान्ताः ये शब्दाः ते अव्ययसंज्ञां लभन्ते इति भाष्यकारः प्रतिपादयति। अत्र एवमेव वति, तेन तुल्यं क्रिया चेत् वतिः इति विहिता या वति प्रत्यय तस्य ग्रहणं भवति। अत्र अथवा इत्यादिना पुनः अपि प्रतिपादित, अथवा पुनरस्तु अविभक्तिशब्दः अव्ययसंज्ञो भवति, अर्थात् विभक्तिशब्दः अव्ययसंज्ञो भवति। भाष्यकारः पुनः अपि तम् आक्षेपं स्मारयति यतो अभिव्यक्तिः इति कथनेन इतरेत्राश्रयदोषस्य प्रसङ्गः भवद्भिः उपपादितः, तस्य का स्थितिः स्यात्। भाष्यकारः स्वयमेव तस्य निराकरणं विदधाति, नैष दोषः इदं तावत् अयं प्रष्टव्यः, यद्यपि तावद् वैयाकरणः विभक्तिलोपम् आरभमाणः अव्यक्तिकान् शब्दान् प्रयुञ्जते। एवमपि दृश्यते यत्र विभक्तिर्लोपः भवति, यथा इदम् इमे इमानि, वारि वारिणि वारिणि, एवमेव तत्र षट् संज्ञकाः ये शब्दाः सन्ति यथा कति कति इति भवति, एवं रूपेण पञ्च पञ्च, अत्र चषसोर्लुप् भवति षड्भ्यो लिखित सूत्रेण, वारि वारिणि वारिणि इत्यत्र वारि इत्यत्र, अत्रापि तत्र समोर तत्र सूत्रं यद् वर्तते अत्र तेन लुक् भवति, तो तादृश विभक्तिलोपम् आरभमाण अव्यक्तिकान् शब्दान् प्रयुञ्जते, तेषां तथा प्रयोगः भवति। तत्र नियमः कश्चन वर्तते, यः शिष्यते स लुप्मानार्था विधायि, यद्यपि सा प्रकृतिः तत्र विभक्तेरर्थमपि कथयति तथापि तत्र अव्यक्तिकान् एव शब्दान् प्रयुञ्जते व्याकरणः। ये त्वेते वैयाकरणेभ्यो अन्ये मनुष्याः कथं ते अभिहितकान् शब्दान् प्रयुञ्जते, तत्रापि प्रश्नः भवति, यश्च वैयाकरणः स जानाति अस्मिन् शब्दे इयं विभक्तिर्वर्तते, एतस्मिन् शब्दे इयं विभक्तिर्वर्तते। तो तादृशां विभक्तिं ज्ञात्वा तत्र विभक्तेर्लुकं च विधाय अभिहितकान् शब्दान् प्रयुञ्जते। किंतु ये अवैयाकरणाः सन्ति ते तु तत्र विभक्ति विषये किमपि न जानन्ति, तथापि ते अभिहितान् शब्दान् प्रयुञ्जते, कथं तेषां तथा ज्ञानं स्यात्, कथं तेषां प्रयोगः वर्तते इति प्रश्नः। अस्य उत्तरं वदति भाष्यकारः, अभिज्ञाश्च पुनः लौकिकाः एकत्वादीनाम् अर्थानाम्, अर्थात् यद्यपि ते विभक्तिं नैव जानन्ति, तथापि अयं शब्दः एकत्व विषये प्रयुज्यते, अयं द्वित्व विषये प्रयुज्यते, अयं बहुत्व विषये प्रयुज्यते। तो एकत्वादीनाम् अर्थानां ते अभिज्ञाः भवन्ति लौकिकाः जनाः अवैयाकरणः, तो तद्रीत्या तेषां प्रयोगं विदधति। भाष्यकारः कथयति, आतश्चाभिज्ञाः एवम् अन्येन हि वचनेन एकम गाम क्रीणन्ति, अन्येन द्वौ, अन्येन त्रि। तो अन्येन वस्नेन इत्यर्थ अर्थ भवति वस्नः मूल्यम्, अन्येन वस्नेन अन्येन मूल्येन एकम गाम क्रीणन्ति, अन्येन वस्नेन अर्थात मूल्येन द्वौ गावौ क्रीणन्ति,
और अन्येन वसनेन मूलेन अर्थात त्रीन गावः क्रीडन्ति किंतु अभिज्ञाश्च न च प्रयुञ्जते किंतु ये अभिज्ञा सन्ति ते तादृशं प्रयोगं न कुर्वन्ति एतदेव एतत् संदृश्यताम् अर्थरूपम् एवं जातीयकम् येन अत्र विभक्ति न भवति तो यत्र संख्यायाः लिंगस्य अविवक्षा भवति एवं भूतः यः शब्दः तादृशस्य शब्दस्य प्रयोगः अव्ययत्वेन भवति यतो हि अर्थरूपम् एवं जातीयकम् येन अत्र विभक्ति न भवति येन अर्थात् अव्ययेन व्यक्ति भवति अर्थात् तस्य तत्र अव्यादासुकः इति सूत्रेण लोपः भवति अत्र लोपः अपि शब्दनित्यत्ववादे तेषां विभक्तीनाम् अप्रयोग एव मन्यते इत्यर्थः तो तच्चापि एतदेव अनुगम्यमानं दृश्यताम् तत्र तद्रीत्या अत्रापि तथैव अनुगम्यमानं दृश्यताम् तथैव अत्रापि ज्ञातव्यं भवति किञ्चित् अव्ययं विभक्त्यर्थप्रधानं किञ्चित् क्रियाप्रधानं अर्थात् केनापि अव्ययशब्देन विभक्तर्थस्य ज्ञानं क्रियते कस्यचित् अव्ययशब्देन केनचित् अव्ययशब्देन क्रियायाः ज्ञानं क्रियते यथा उच्चैः नीचैः यौ शब्दौ वर्तेते एतौ शब्दौ विभक्त्यर्थप्रधानौ वर्तेते एवं हिरुक् पृथक् इति शब्दौ क्रियाप्रधाने वर्तेते तत्र क्रियायाः ज्ञानं भवति तदितश्चापि कश्चित् विभक्त्यर्थप्रधानः कश्चित् क्रियाप्रधानः एवं तद्धितः अपि प्रत्ययः तादृशः भवति यदा सप्तम्यास्त्रण् इति सूत्रेण सप्तम्यर्थे त्रण् प्रत्ययः तो तादृश त्रल प्रत्ययान्त शब्द अव्यय अव्ययसंज्ञक तत्र यत्र इति प्रभृतयः एते विभक्त्यर्थ प्रधानः भवन्ति एवं विना नाना एतौ शब्दौ क्रिया प्रधानो भवतः तो न चैतयोः अर्थयोः लिंग संख्याभ्याम योगः अस्ति अत्र विभक्त्यर्थ प्रधानेपि तत्र लिंग संख्ययोः योगः न भवितुम् अर्हति क्रिया प्रधान विषयेपि लिंग संख्ययोर योगः न भवितुम् अर्हति अर्थात लिंग संख्याभ्याम संबंधः न भवितुम् अर्हति इति कृत्वा तत्र विभक्तीनां प्रयोगः न भवति तस्य कारणम् इत्थं वर्तते अतैव तेषां अव्ययसंज्ञा भवति अत्र सूत्रस्यापि असर्वविभक्ति इत्यस्य किं तात्पर्यम् एतस्यापि विषये भगवान् भाष्यकारः सम्यक्तया व्याख्याति सह कथयति अथापि असर्वविभक्ति इत्युच्यते एवमपि न दोषः असर्वविभक्तिः एतत् यः शब्दः उच्यते अत्रापि कश्चन दोषः नास्ति कथम् इदं चापि अद्यत्वे अतिबहु क्रियते एकस्मिन् एकवचनं द्वयोर्द्विवचनं बहुषु बहुवचनं किं तर्हि एकवचनम् उत्सर्गतः करिष्यते यथा पूर्वम् अस्माभिः उक्तमासीत् तत्र तद्दृष्ट्या अत्र भगवान् भाष्यकारः वदति यत इदं चापि अद्यत्वे अतिबहु क्रियते अर्थात अत्यंतं बहु क्रियते इत्यर्थः एकत्व विवक्षां एकवचनं भवति द्वित्व विवक्षायां द्विवचनं भवति बहुत्व विवक्षां बहुवचनं भवति तो अत्र कथम एकवचनं क्रियते कथम तर्हि यतो हि अत्र तु एकत्वादीनां विवक्षैव नास्ति तर्हि कथम स्यात् भगवान भाष्यकारः कथयति एकवचनम् उत्सर्गः करिष्यते अर्थात यत्र कापि संख्या न विवक्षिता भवति तत्रापि एकत्व संख्या भवत्येव इति सामान्येन स्वीक्रियते सर्वैरपि आचार्यैः तथैव भाष्यकारः अपि वदति एवं यत्रापि किमपि लिंगं न भवति तत्र नपुंसकलिंगं भवति इत्यपि क्वचित् व्यवहारः दृश्यते तो तस्य द्विबहवोरर्थयोः द्विवचन बहुवचने बाधके भविष्यति तो तस्य नाम एकवचन उत्सर्गतम उत्सर्गः यः उत्सर्गः यत् एकवचनं वर्तते यदा द्वितीयविवक्षा भवति तदा द्विवचनं तस्य बाधकं भविष्यति एवं यदा बहुत्वविवक्षा भवति तदा बहुवचनं तस्य बाधकं भविष्यति अतः भाष्यकारः कथयति तस्य द्विबहवोरर्थयोः
द्विवचन बहुवचने बाद के भविष्य था अर्थात द्विबहवो और अर्थयो अर्थात द्वित्व विवक्षा बहुत विवक्षयो सत्वात् द्विवचन बहुवचने बाद के भविष्य तत्र द्विवचन भविष्यति बहुवचन भविष्यति। तर्हि अत्र असर्विभक्ति तस्य विग्रह किं स्यात्, अत्र विग्रह विषये चिंतनं करणीयम्। भाष्यकारः कथयति एतस्य विग्रह इत्थं न करणीयम्। कथं न करणीयम्? न सर्वाः असर्वाः असर्वा विभक्तः यस्मात् इति, एवं विग्रह न करणीय। तर्हि कथं भूतः विग्रह करणीयः? न सर्वा इति असर्वा, असर्वा विभक्तिः अस्मात् इति। तो त्रिकम पुनर्विभक्ति संज्ञम, त्रिकम पुनर्विभक्ति संज्ञम एतस्य किं तात्पर्य? अर्थात सुऔजस अमौषष्टाभ्याम एवं तत्र सप्त तत्र त्रिकाणि सन्ति येषां समेषां विभक्ति संज्ञा भवति। अत्र विभक्तित्वेन एकवचनस्यैव अत्र समेषां ग्रहणं भवति, अतएव न सर्वा असर्वा असर्वा विभक्ति अस्मात् एव रूपेण अत्र ग्रहणम्, अर्थात समेषामपि विभक्तीनां यद् एकवचनं तत् उत्सर्गतः भविष्यति। अत्र एतत् कथं कथितं वर्तते? अर्थात इत्थं न स्वीक्रियते चेत् तर्हि यथा तत्र अव्ययी भाव से अव्यय संज्ञा भवति, तत्र एकवचनं जायते यथा उपकृष्णम् इति भवति, कृष्णस्य समीपं उपकृष्णम्। अत्र उपकृष्णम् इत्यत्र नपुंसकलिंगे विभक्तिर्लोपे सति तत्र उपकृष्णम् इति भवति, किन्तु तत्रापि तत्र तृतीया सप्तमी और बहुलम इत्यत्र लुक भी भवति अम्भावो भी भवति। तो अत्र एतस्य स्वरूपं कथं सिद्धं स्यात् इति कृत्वा सर्वासां विभक्तीनां एकवचनं भवति इति तत्र शास्त्रकारैः विचारितं वर्तते। एवमेव अत्र भाष्यकारः अपरमपि किञ्चित् वदति, एवं गते कृत्यपि तुल्यमेतत् मान्तस्य कार्यं ग्रहणं न तत्र ततः परे चाभिमता न कार्यास्त्रयः कृदर्थः ग्रहणेन योगः। अर्थात यदा असर्वा विभक्तिः अस्मात् इति विग्रह क्रियते तदा एवं विज्ञाते सति एतल्लक्षणम् अत्र एतत्स्वरूपम् अत्र सूत्रस्य भवितव्यम् असर्वविभक्त्यव्ययम् इति सूत्रम स्यात्। तो असर्वविभक्त्यव्ययम् यस्मात् सर्वाः विभक्तयः विभक्तयः नोत्पद्यन्ते तत् असर्वविभक्तिः, तो असर्वविभक्त्यव्ययम् इति सूत्रम स्यात्। तेन एतानि तत्र पञ्चसूत्रेण कर्तव्या भवति, एतत् सर्वविभक्तित्वं कृत्यपि तुल्यं स्यात् यथा यस्य कृण्वेजन्तः इति अभ्यसंज्ञा इष्यते, यस्य तत्र मान्तस्य तुल्यमेतत् कृत्यापि, कृत्यर्थात् कृत्यपि तुल्यम्, एवं कृण्वेजन्तः इत्यनेन अभ्यसंज्ञा इष्यते, तत्र मान्तस्य भवति, एवं कृण्वेजन्ते स्म्यात् सूत्रात् परे कृदर्थाय कृत्संज्ञाः विधेयः तातोसुन कसुन इत्यादयः तेषाम् अभ्यसंज्ञा भवति, एवं ग्रहणेन योगः ग्रहणेन अर्थात उच्चारणेन प्रतिपदम उच्चारण येषां भवति, तो योगाश्च न कर्तव्याः। अर्थात अत्र एतानि यानि सूत्राणि अव्ययसंज्ञा बोधकानि सन्ति तत्र एतानि पञ्चसूत्राणि सन्ति, कानि च तानि कथयामस्तावत्। अत्र एतानि सूत्राणि भवन्ति तत्र पञ्चसूत्राणि, एतेषाम् आवश्यकता न वर्तते, तत्र स्वरादिनिपातमव्ययम् इत्यनेनैव अव्ययसंज्ञा स्यात्, तत्र अवसव्ययसंज्ञा विधायकानि एतानि सूत्राणि सन्ति, तत्र तश्चासर्वव्यक्तिः कृण्वेजन्तः त्वातोऽसुन् कसुनः अव्ययी भावश्च
एतानि पंच सूत्राणि यथा स्वराज निपातम अव्ययम इति प्रथम सूत्रम द्वितीय तथा सर व्यक्ति तृतीय कृण्वे जनता चतुर्थक तौसुन कसुना अव्ययी भावश्य इति पंचम सूत्र एतेषां पंच सूत्राणाम अत्र आवश्यकता न भविष्यति केवलम एकेनैव सूत्रेण सर्वं स्यात् तथा स्वराज निपातम अव्ययम इत्यनेनैव एतेषां समेषां अव्ययसंज्ञा भवितुम् अर्हति इत्थं तत्र भाष्यकार प्रतिपादयति। अग्रे तत्र कथयति कृतद्धितानां ग्रहणं तु कार्यं संख्या विशेषं ह्यभि निश्चिताश्च ये अर्थात तेषां प्रतिषेधो भवति इति वक्तव्यम्। अत कृतद्धितानां ग्रहणं तु कार्यं संख्या विशेषे संख्या विशेषं अभिनिश्चिता ये संख्या विशेषे निश्चिताः तेषां कृतद्धितानां ग्रहणं तत्र कार्यं अर्थात तेषां प्रतिषेधः भवति अर्थात तेषां अभ्यसंज्ञा न भवति। इह माभूत एकः द्वौ बहुवा इत्यत्र न स्यात् यतो हि अतएव अत्र असर्वविभक्ति कथनं वर्तते। तस्मात् स्वरादि ग्रहणं च कार्यं कृतहितानां ग्रहणं च पाठे। तो स्वरादि ग्रहणं कार्यं अर्थात स्वराद निपत्यम निपातमप्यति सूत्रमेव कार्यं कृतहितानां संख्या विशेष तत्र सत्वात् तेषां तत्र तादृशाः तेषां तद्धितानां पाठात्र करणीय येषाम् अव्ययसंज्ञा भवति तेषां तत्र गणनं परिगणनम् अपि करणीयम् अतएव परिगणनम् अत्र भाष्यकारेण कृतं वर्तते। अग्रे भाष्यकारः कथयति पाठेन इयम् अव्ययसंज्ञा कृता स इह न प्राप्नोति अर्थात येषां भवान् कथयति यत् स्वरादिनिपातम् अव्ययम् इत्यनेनैव तत्र ग्रहणं स्यात् पंचसूत्री न कार्य तत्र दोषः भवति। पाठेन इयम् अव्ययसंज्ञा कृता स इह न प्राप्नोति यथा परमोच्चैः परमनीचैः अत्र कथं स्यात् यतो हि अच्च ऊचैः नीचैः इत्यस्य तु पाठः वर्तते किन्तु परमोच्चैः परमनीचैः इत्यस्य पाठः नास्ति तत्र अत्र कथं स्यात्। भाष्यकारः वदति तदन्तविधिः न भविष्यति अत्र तदन्तविधिः स्यात् अत्र तदंत विधौ विधौ सति अत्र कार्यं भविष्यति तदा उच्यते यदा तदंत विधिना कार्यं भविष्यति तर्हि अत्युच्चैः इत्यत्रापि स्यात् अत्र कथं वार्यते तदा उच्यते उपसर्जनस्य न इति प्रतिषेधो भवति अर्थात उपसर्जन से प्रतिषेध न भवति। अत्र प्रश्न भवति यत् उपसर्जन से प्रतिषेध विषय यत् कथनं वर्तते तत्र सर्वनाम संज्ञा विषय वर्तते न तु अव्यय संज्ञा विषय संज्ञोपसर्जनी भूतास्तु न सर्वादयः इत्येव रूपेण तथा प्रतिपादितं अव्यय संज्ञा विषय तु न किमपि प्रतिपादितं तर्हि कथम् अयं प्रतिषेधः भवितुम् अर्हेत्। तद्दृष्ट्यैव भाष्यकार कथयति उपसर्जनस्य नेति प्रतिषेधो भवति अर्थात उपसर्जनस्य तत्र अव्ययसंज्ञा प्रतिषेधः न भविष्यति अत्युच्चैः अत्युच्चैसौ इत्यत्र प्राप्स्यति तदा उच्यते स्वतर्हि प्रतिषेधो वक्तव्यः तत्र प्रश्न आक्षेपः भवति यदा प्रतिषेधस्य प्रतिपादकं किमपि वाक्यं नास्ति तर्हि प्रतिषेधवाक्यमपि कथनीयम्। भाष्यकार कथयति सह प्रतिषेध न वक्तव्य तरी कथम वारणम स्यात् सर्वनाम संज्ञायां प्रकृतः प्रतिषेध इह अनुवर्तिष्यते अर्थात सर्वनाम संज्ञायां यत्र संज्ञोपसर्जनी भूतास्तु न सर्वादा यथा उक्तं वर्तते अत्रापि तस्य अनुवृत्ति स्यात् सवै तत्र प्रत्याख्यायते यतो हि तत्र तस्य प्रत्याख्यानं वर्तते संज्ञोपसर्जनी भूतास्तु न सर्वादयः यतो हि असंज्ञायाम् इति कथनेनैव तेषां वारणं जायते तो सवै तत्र प्रत्याख्याय यथा स तत्र प्रत्याख्यायते इहापि तथा शक्यः प्रत्याख्यात तत्र समाधानं क्रियते तस्य तथा प्रत्याख्यानं वर्तते यदा प्रत्याख्यानं वर्तते तस्य किं तात्पर्यम् अर्थात सह सिद्धांत तत्रापि स्वीकृतः नास्ति तो अत्र सह सिद्धांत कथं स्वीकृतः स्यात् इति प्रश्नः।
भाष्यकार कथयति आ यथा सतत्र प्रत्याख्यायते इहापि तथा शक्यः प्रत्याख्यातुम्। तात्पर्यं कथम्? अर्थात् सर्वनाम विषये तत्र उक्तं वर्तते यत् सर्वनाम शब्दः संज्ञावाचकः, तत्र सर्वनाम इति महती संज्ञा वर्तते, तो या महती संज्ञा भवति सा अन्वर्थिका भवति, तो सर्वेषां नाम सर्वनाम, तो सर्वार्थवाचकत्वं यस्य वर्तते तस्यैव तत्र सर्वनाम संज्ञा भविष्यति। यः संज्ञावाचकः यः सर्वाधिगण पठितः शब्दः भवति स कस्यापि एकस्य वाचकः भवति, सर्वेषां वाचकः न भवति, कृत्वा तस्य सर्वनाम संज्ञा न भवितुमर्हति। एवं यः यः शब्दः उपसर्जनं भवति सापि स शब्दोऽपि कस्यचित् एकस्य विशेषणत्वात् एकस्य वाचकः भवति, सः सोपि शब्दः सर्वेषां वाचकः न भवति इति कृत्वा यः उपसर्जनशब्दः यश्च संज्ञावाचकः शब्दः तस्य सर्वनाम संज्ञा न भविष्यति। अत्र कथं प्रत्याख्यानं स्यात्? अत्र तस्य प्रयोगः स्यादेव। भाष्यकारः कथयति महतीयं संज्ञा क्रियते इमपि च महती संज्ञा क्रियते। यथा सर्वादीन सर्वनामानि इत्यत्र सर्वनाम संज्ञा महती संज्ञा वर्तते, एवम् अत्र स्वरादिनिपातम् अव्ययम् इत्यत्र अव्ययम् इत्यपि संज्ञा महती संज्ञा वर्तते, यतो हि संज्ञायाः स्वरूपं कीदृशं भवति? लघीयः स्वरूपं भवति, अत्र तु बृहत् स्वरूपं वर्तते। समाध्येतुः इयमपि संज्ञा तत्र अन्वर्थिका भविष्यति। अतः भाष्यकारः वदति कुत एतत् लघ्वर्थं हि संज्ञाकरणं, तत्र महत्याः संज्ञायाः करणे एतत् प्रयोजनम् अन्वर्थसंज्ञा विज्ञायेत। अन्वर्थसंज्ञापि तत्र अव्यय इत्यस्य किं तत्र स्वरूपं वर्तते? न व्येति इति अव्ययम्, अर्थात् यत् न व्येति विकारं न प्राप्नोति तद् अव्ययं भवति। को पुनर्न व्येति, अर्थात् तत्र स्वरूपे तत्र विकारः कथं न भवति इति प्रश्नः। भाष्यकारः कथयति स्त्रीपुण्यपुंसकानि सत्त्वगुणाः, अर्थात् सत्त्वगुणः नाम तत्र सत्त्वगुणः रजोगुणः तमोगुणः, एतेषां तत्र स्थितिः भवति। यत्र सत्त्वादीनां साम्यावस्था तत्र नपुंसकं, यत्र उपचयः पुंस्त्वं, यत्र अपचयः स्त्रीत्वम्, एवं रूपेण तत्र व्याख्यातं वर्तते। एवम् एकत्व द्वित्व बहुत्वानि अपि तथैव सन्ति, यत्र एकत्व विवक्षायां तत्र एकवचनं, यत्र द्वित्व विवक्षायां द्विवचनं, बहुत्व विवक्षायां बहुवचनं। तो एतान् अर्थान् केचित् वियन्ति केचित् न वियन्ति, अर्थात् सत्त्वादिगुणान् एकत्वादीन् च अर्थान् ये वियन्ति, अर्थात ये एतैः यस्मिन् शब्दे विकाराः भवन्ति ते अव्ययसंज्ञकाः न भवितुम् अर्हन्ति। केचिन् न वियन्ति अर्थात केचिन् एतैः विकारं न प्राप्नुवन्ति, तो ये न वियन्ति तदव्ययम्। सत्त्वादिगुणैः एकत्वादिधर्मैश्च यत्र विकारः किमपि कश्चन न भवति ते शब्दाः एवं भूताः अव्ययसंज्ञकाः भवन्ति। अत्र एतत् किमपि वाक्यं वर्तते वा स्वयमेव अत्र प्रतिपादनं क्रियते, तत्र भगवान् भाष्यकारः स्वयमेव स्मारयति पद्यमिदं सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न वेति तदव्ययम्। अर्थात् त्रिषु लिङ्गेषु सदृशं, त्रिषु लिङ्गेषु पुंस्त्वे स्त्रीत्वे नपुंसकत्वे च एषां सदृशं रूपं भवति, तत्र लिङ्गदृष्ट्या किमपि कश्चन विकारः न भवति। एवं सर्वासु च विभक्तिषु प्रथमादिषु सप्तसु विभक्तिषु यत्र पुंस्त्वे स्त्रीत्वे नपुंसके कुत्रापि तत्र विकारः न भवति। वचनेषु च सर्वेषु एवं एकवचने द्विवचने बहुवचन विषयेपि यत्र कश्चन विकारः न भवति,
यन्न व्येति तत् अव्ययम् सैव शब्दः अव्यय संज्ञां लभते तदेव अव्ययत्वेन तस्य प्रयोगः क्रियते। तो अनया दृष्ट्या अत्र एवं भूता यः शब्दः तस्य ग्रहणं करणीयं, तस्य अव्यय संज्ञा भवति, एवं अव्यय शब्दस्य अत्र व्याख्यानं क्रियते। अनेन सर्वेषां अव्ययानाम् अनया रीत्या तत्र ग्रहणं कर्तुं शक्यते। इत्थं भूयान् विचारः भाष्यकारेण एतस्मिन् सूत्रे विहितः वर्तते। एवमेव अपरं सूत्रं वर्तते कृण्वे जन्तः इति सूत्रं। कृण्वे जन्तः इति सूत्रस्य व्याख्यानं पूर्वं सिद्धान्तकौमुद्यां कथं भूतम् आगतं वर्तते अत्रापि प्रतिपादनमस्ति। तत्र सिद्धान्तकौमुद्यां कथितमस्ति कृद यो मान्तः एजन्तश्च तदन्तम् अव्ययं स्यात्। एवं भूतः कृदन्तशब्दः यः मान्तः भवति अथवा एजन्तः भवति तादृशः शब्दः अव्ययसंज्ञां लभते। अत्र मान्तः इत्युक्ते यत्र णमुल प्रत्ययः, यत्र अम् प्रत्ययः, आम् प्रत्ययः, एवं भूताः शब्दाः मान्ताः भवन्ति, विशेषतः तत्र णमुल प्रत्ययन्तः शब्दः। एवम् एजन्तश्चापि भवन्ति शब्दः। एजन्ताः शब्दाः इत्थं यथा तत्र तुमर्थे सेनसे इति सूत्रेण तत्र असे प्रभृतयः प्रत्ययाः ये सन्ति, एवं तत्र शद्ध्यै प्रत्यान्तुमर्थे से इत्यादि सूत्रेण शद्ध्यै प्रत्यान्ताः यः शब्दः भवति। एवं भूताः शब्दाः तत्र एजन्ताः भवन्ति। तो एतेषां मान्तानाम् एजन्तानां शब्दानां तद्धितान्तानाम् अव्ययसंज्ञा भवति। तत्र प्रयोगत्वेन स्मारं स्मारं जीवसे पिबध्ये एतानि उदाहरणानि तत्र सिद्धान्तकौमुद्यां तत्र प्रदर्शितानि सन्ति। अत्र भाष्यकारः तदेव सर्वम् उत्थाप्य एतस्य व्याख्यानं करोति सूत्रस्य। प्रश्नः एव भवति कथमिति विज्ञायते कृदयो मकारान्तः इति आहुषित कृदन्तं यत् मकारान्तम्। अर्थात् कृत् कृत् मे जन्तः, कृच्च कृण् मे जन्तः। अत्र कृदियो मकारान्तः इति कृण्मो इत्यस्य अर्थः अथवा कृदन्तं यत् मकारान्तम् इत्यर्थः कः अर्थः अत्र करणीयः? भाष्यकारः तद् पृच्छति तत्र एवं भूतः प्रश्नः किमर्थम् आगतः, किं कारणं तस्य, अथवा कृदियो मकारान्त इति विग्रहविधाने अथवा कृदन्तं यत्मकारान्तम् इति विग्रहविधाने वा को वा विशेषः इति प्रश्नः भवति। भाष्यकारः कथयति यदि विज्ञायते कृदियो मान्तः कारयाञ्चकार हरयाञ्चक हारयाञ्चकार इत्यत्र न प्राप्नोति, यतोहि यत्र कार्याञ्चकार हारयाञ्चकार अत्र अत्र कृदियो मान्तः मान्तः इति रूपेण अत्र तादृशं मान्तत्वम् अत्र नास्ति। अतः कृदयो मकारान्तः इत्युक्ते अत्र अव्ययसंज्ञा कार्याम् इति भागस्य हार्याम् इति भागस्य न स्यात्। अथ विज्ञायते कृदन्तं यन्मान्तम्, तर्हि कृदन्तं यन्मान्तं तर्हि कार्याम् हार्याम् इति कृदन्तं मान्तं भवति, अतः अत्र तु अव्ययसंज्ञा भवितुमर्हेत्। किन्तु अत्र कृदन्तं यन्मान्तम् एवं भूतः विग्रहः क्रियते तर्हि प्रतामो प्रतामः इत्यत्रापि अव्ययसंज्ञा, तु अत्र कृदन्तं मान्तम् अथ प्रतामो इति शब्दोऽपि भवति, प्रतामः इत्यपि भवति, एतेषामपि अव्ययसंज्ञा भविष्यति। तर्हि किं करणीयमत्र? भाष्यकारः कथयति यथा भवते रोचते तथैव करोतु न,
किम भवते रोचते तत्र यथेच्छसि तथास्तु। अर्थात उभय विग्रहे अत्र कार्तुम कार्यम कर्तुम शक्यते। तरी भाष्यकारः कथे भवतु यदा इच्छैव अत्र प्रधान वर्तते तो अस्तु तावत् कृदियो मानतः इति एवं रूपेण विग्रह क्रियते। तरी प्रश्न भवति पुनः तरी कार्यांचकार हार्यांचकार एतेषां साधुत्वं कथं स्यात् अव्ययसंज्ञा कथं स्यात्। तदा उच्यते किं पुनरत्र अव्ययसंज्ञया प्रार्थते। अर्थात अव्ययसंज्ञा विधानेन अत्र किं कार्यं साधनीयं स्यात् भवता। भाष्यकारः कथयति यदा अत्र अव्ययसंज्ञा स्यात् अव्ययात् इति लुक् यथा स्यात् अव्यादा सुपा इतने लुक् भविष्यति। तरी उच्यते तरी लुगरथम एतत् एतस्य अव्ययसंज्ञा यत् प्रयोजनं भवता उक्तं तन्नोचितं। कदम मा भूदेवं आमः इत्येवं भविष्यति। आमन्तात् विहितः यः किमपि प्रत्ययः तस्य कश्चन प्रत्ययः तस्य आमः इत्यनेव लोपः स्यात्। किमर्थं तत्र अव्ययसंज्ञायाः विधानस्य प्रयोजनं वर्तते। भाष्यकारः कथयति एवं नास्ति न सिद्ध्यति। तत्र ली ग्रहणम तत्रानुवर्तते। अर्थात तत्र लिंग लिट लकारस्य तत्र प्रयोग ली ग्रहणम तत्रानुवर्तते। ली ग्रहणम निवर्तिष्यते अर्थात निवृत्ति अपि तत्र ली इत्यस्य विषयात् अन्यस्य विषयात्। तो यदि निवर्तते प्रत्यय मात्रस्य लुक् प्राप्नोति। यदि निवर्तते ये प्रत्यय सर्वेषां लुक् प्राप्नोति। अत्र किम आवश्यकं वर्तते प्रत्ययमात्रस्य लुक् तत्र आवश्यकं वर्तते। इष्यते च प्रत्ययमात्रस्य लुक् आतश्चेष्यते एवं व्याय क्रिञ्चानुप्रयते लिट् इति। यतोहि अत्र तदैव लिट् परक्रीभु इत्येषाम् अनुप्रयोगः तत्र भवति। यदि च प्रत्ययमात्रस्य लुक् भवति तदा एतत् उत्पन्नं भवति। यदा प्रत्ययमात्रस्य लुक् भवति तदा क्रिञ्चानुप्रयते लिट् इति सूत्रस्य तत्र स्थिति भवति। अस्माद्धेतोः अत्र अव्ययसंज्ञायाः प्रयोजनं वर्तत एव इति भाष्यकारः प्रतिपादयति। अथवा पुनरस्तु कृदन्तं जन्मान्तम् एतदपि अस्ति तर्हि अत्र दोषः न स्यात् कार्यञ्चकार हार्यञ्चकार इत्यत्र। किन्तु प्रतामौ प्रतामः इत्यस्य या अतिव्याप्तिः अव्ययसंज्ञायाः तत्र किं स्यात्। भाष्यकारः कथयति आचार्य प्रवृत्तिर्ज्ञाप्यति न प्रत्ययलक्षणेन अव्ययसंज्ञाया भवति। अर्थात प्रत्ययलक्षणेन अव्ययसंज्ञायाः प्रयोजनं न सिद्ध्यति। एतत् असत् किं तात्पर्यं यदयं प्रशान शब्दं स्वरादिषु पठति। तो स्वरादिगणे प्रशान शब्दस्य तादृशः पाठः वर्तते। अत्र मोनोधातु इति नकारस्य असिद्धत्वात् अत्र अव्ययत्वं भवत्येव अतः तत्र कश्चन दोषः नास्ति इति भाष्यकारः तत्र पठति। एवं रूपेण भूयान् विचारः कश्चन अत्र सञ्जातः। अग्रेपि तादृशः विचारः वर्तते यतोहि समयः अत्र तादृश सम्पूर्णस्य विचारस्य कृते अल्पः वर्तते इति कृत्वा अत्रैव विरम्यते। आगामिनि दिने एतस्मिन् विषये अन्यो विचारः भविष्यति। अतः सर्वेभ्यो नमः इत्येव उक्त्वा विरमामि साधु।